ब्रह्म पुराणम अष्ट पंचाशत्तमोध्याय नरसिंह महात्म्य वर्णनम। ब्रह्मोवाच एवं दृष्ट्वा बलं कृष्णं सुभद्रां प्रणीपत्य च धर्मं चार्थं च कामं च मोक्षं च लभते ध्रुवम्। निष्क्रम्य देवतागारात् कृतकृत्यो भविन्नरः प्रणम्यायतनं पश्यात् व्रजेत् तत्र समाहितः। इन्द्रनील मयो विष्णोर् यत्रास्ते वालुकावृतः अन्तर्धान गतं नत्वा ततो विष्णुपुरं व्रजेत्। सर्वदेव मयो योऽसौ हतवानः सुरोत्तमम् स आस्ते तत्र भो विप्राः सिंहार्ध कृत विग्रह। भक्त्या दृष्ट्वा तु तं देवं प्रणम्य नर केसरीं मुच्यते पातकैर्मर्त्यः समस्तैर्नात्र संशयः। नरसिंहस्य ये भक्ता भवन्ति भुवि मानवाः न तेषां दुष्कृतं किञ्चित् फलं स्याद्यद्य दीप्सितम्। तस्मात् सर्व प्रयत्नेन नरसिंहं समाश्रयेत् धर्मार्थकाम मोक्षाणां फलं यस्मात् प्रयच्छति। मुनय ऊचुः माहात्म्यं नरसिंहस्य सुखदं भुवि दुर्लभम्। यथा कथयसे देव तेन नो विस्मयो महान्। प्रभावं तस्य देवस्य विस्तरेण जगत्पते श्रोतुमिच्छामहे ब्रूहि परं कौतूहलं हिनः। यथा प्रसीदेद्देवोऽसौ नरसिंहो महाबलः भक्तानामुपकाराय ब्रूहि देव नमोऽस्तु ते। प्रसादान्नरसिंहस्य या भवन्त्यत्र सिद्धयः ब्रूहिता कुरु चास्माकं प्रसादं प्रपीतामह। ब्रह्मोवाच शृणुध्वं तस्य भो विप्राः प्रभावं गदतो मम अजितस्य प्रमेयस्य भुक्तिमुक्तिप्रदस्य च। कश्शक्नोति गुणान् वक्तुं समस्तां तस्य भोद्विजाः। सिंहार्धकृतदेहस्य प्रवक्ष्यामि समासतः। या काश्चित् सिद्धयश्चात्र श्रूयन्ते दैवमानुषाः प्रसादात्तस्य ता सर्वाः सिद्ध्यन्ति नात्र संशयः। स्वर्गे मर्त्ये च पाताले दिक्षुतो ये पुरे नगे प्रसादात्तस्य देवस्य भवत्यव्याहता गतिः। असाध्यं तस्य देवस्य नास्त्यत्र सचराचरे। नरसिंहस्य भो विप्राः सदा भक्तानुकम्पिनः। विधानं तस्य वक्ष्यामि भक्तानामुपकारकम् येन प्रसीदेच्चैवासौ सिंहार्धकृतविग्रहः। शृणुध्वं मुनीशार्दूलाः कल्पराजं सनातनं नरसिंहस्य तत्त्वं च यन्न ज्ञातं सुरासुरैः। शाखया वकमूलैस्तु फलपिन्याक सप्तुकैः। पयो भक्षेन विप्रेन्द्रा वर्तयेत् साधकोत्तमः।
कोशकौपीन वासाश्च ध्यानयुक्तो जितेन्द्रियः अरण्ये विजने देशे पर्वते सिंधु संगमे ऊषरे सिद्धक्षेत्रे च नरसिंहाश्रमे तथा प्रतिष्ठाप्य स्वयं वाप्य पूजां कृत्वा विधानतः द्वादश्यां शुक्लपक्षस्य उपोष्य मुनि पुंगवाः जपे लक्षाणि वैविंशन् अनसा संयतेन्द्रियः उपपातक युक्तश्च महापातक संयुतः मुक्तो भवेत् ततो विप्राः साधको नात्र संशयः कृत्वा प्रदक्षिणं तत्र नरसिंहं प्रपूजयेत् पुण्यगन्धादिभिर्धूपैः प्रणम्य शिरसा प्रभुम् कर्पूर चंदनक्ताणि जाति पुष्पाणि मस्तके प्रदद्यान् नरसिंहस्य ततसिद्धि प्रजायते भगवान् सर्वकार्येषु न क्वचित् प्रतिहन्यते तेजसोढुं न शक्तास्योर् ब्रह्म रुद्राधय सुराः किं पुनर्दानवालोके सिद्धगंधर्व मानुषाः विद्याधरा यक्षगणाः सकिन्नर महोरगाः मंत्रं यानासुरान् हन्तुं जपन्त्येकेन्य साधकाः ते सर्वे प्रलयं यान्ति दृष्ट्वा दित्याग्निवर्चसः सकृज्जप्तं तु कवचं रक्षेत् सर्वमुपद्रवम् द्विर्जप्तं कवचं दिव्यं रक्षते देवदानवात् गन्धर्वा किन्नरा यक्षा विद्याधर महोरगाः भूता पिशाचा रक्षांसि ये चाण्ये परिपन्तिनः त्रिर्जप्तं कवचं दिव्यं अभेद्यं च सुरासुरैः द्वादशाभ्यन्तरे चैव योजनानां द्विजोत्तमाः रक्षते भगवान् देवो नरसिंहो महाबलः ततो गत्वा बिलद्वारम् उपोष्य रजनीत्रयम् पलाशकाष्ठे प्रज्वाल्य भगवन्तं हुताशनम् पलाश समिधस्तत्र जुहुयात्रि मधुप्लुताः द्वेषते द्विज शार्दूला वषट्कारेण साधकः ततो विवरद्वारं तु प्रकटं जायते क्षणात् ततो विषित्तो निःशङ्कं कवचि विवरं बुधः गच्छत संकटं तस्य तमो मोहश्च नश्यति राजमार्ग सुविस्तीर्णो दृश्यते भ्रमराजितः नरसिंहं स्मरं तत्र पातालं विशते द्विजाः गत्वा तत्र जपेत्तत्वं नरसिंहाख्यमव्ययम् ततस्त्रीणां सहस्राणि वीणावादनकर्मणां निर्गच्छन्ति पुरो विप्राः स्वागतं ता वदन्ति च प्रवेशयन्ति ता हस्ते गृहीत्वा साधकेश्वरं ततो रसायनं दिव्यं पाययन्ति द्विजोत्तमाः पीतमात्रे दिव्यदेहो जायते सुमहाबलः क्रीडते सह कन्याभिर्यावदाभूत संप्लवम् भिन्नदेहो वासुदेवे लीयते नात्र संशयः
यदा न रोचते वासस्तस्मान् निर्गच्छते पुनः पट्टं शूलं च खड्गं च रोचनां च मणिं तथा रसं रसायनं चैव पादुकाञ्जनमेव च कृष्णाजिनं मुनिश्रेष्ठा गुटिकां च मनोहराम् कमण्डलं चाक्षसूत्रं यष्टिं सञ्जीवनीं तथा सिद्धविद्यां च शस्त्राणि गृहीत्वा साधकेश्वरः ज्वलद्वह्नि स्फुलिङ्गोऽग्नि वेष्टितं त्रिशिखं हृदि ज्वलद्वह्नि स्फुलिङ्गोर्मे वेष्टितं त्रिशिखं हृदि सकृण्यस्तं दहेत् सर्वं वृजिनं जन्म कोटिजम् विषेण्यस्तं विषं हन्यात् कुष्ठं हन्यात् तनौ स्थितं स्वदेहे भ्रूणहत्यादि कृत्वा दिव्येन शुध्यति महाग्रह गृहीतेषु ज्वलमानं विचिन्तयेत् हृदन्ते वै तत शीघ्रं नश्येयुर्दारुणाग्रहाः बालानां कंटके बद्धं रक्षा भवति नित्यशः घण्टपिण्डकलूतानां नाशनं कुरुते ध्रुवम् व्याधिजाते समिद्भिश्च घृतक्षीरेण होमयेत् त्रिसन्ध्यं मासमेकं तु सर्वरोगान् विनाशयेत् असाध्यं तु न पश्यामि त्रैलोक्ये सचराचरे यां यां कामयते सिद्धिं तां तां प्राप्नोति सध्रुवम् अष्टोत्तरशतं त्वेके पूजयित्वा मृगाधिपम् मृत्तिका सप्त वल्मीके श्मशाने च चतुष्पथे रक्तचन्दन सम्मिश्रा गवां क्षीरेण लोडयेत् सिंहस्य प्रतिमां कृत्वा प्रमाणेन षडङ्गुलां लिम्पितता भूर्जपत्रे रोचनया समालिकेत् लिम्पितता मूर्जपत्रे रोचनया समालिकेत् नरसिंहस्य कंठे तो भद्वा चैव हि मंत्रवेत् जपेत् संख्या विहीनं तो पूजयित्वा जलाशये यावत् सप्ताह मात्रं तो जपेत् संयमितेन्द्रियः जलाकीर्णामुहूर्तेन जायते सर्वमेदिनी अथवा शुष्क वृक्षाग्रे नरसिंहं तु पूजयेत् जप्त्वा चाष्टशतं तत्त्वं वर्षन्तं विनिवारयेत् तमेवं पिञ्जके बद्ध्वा भ्रामयेत् साधकोत्तमः महावातो मुहूर्तेन आगच्छेन्नात्र संशयः पुनश्च धारयेत् क्षिप्रं सप्तसप्तेन वारिणा अथ तां प्रतिमां द्वारे निकनेद्यस्य साधकः गोत्रोत्सादो भवेत् तस्य उद्धृते चैव शान्तिदः तस्मात् तं मुनिशार्दूला भक्त्या सम्पूजयेत् सदा मृगराजं महावीर्यं सर्वकामफलप्रदं विमुक्त सर्वपाप्येभ्यो विष्णुलोकं स गच्छति ब्राह्मणा क्षत्रिया वैश्याः स्त्रियशूद्रान्त्यजातयः सम्पूज्य तं सुरश्रेष्ठं भक्त्या सिंहवपुर्धरम्
मुच्यन्ते चाशो भैर्दुःखैर् जन्मकोटिसमुद्भवैः संपूज्यतम् सुरश्रेष्ठम् प्राप्नुवन्त्यभिवांछितम् देवत्वम् अमारेच्छत्वम् गंधर्वत्वम् च भोद्विजाः यक्षविद्याधरत्वम् च यथान्यच्चाभिवांछितम् दृष्ट्वा स्तुत्वा नमस्कृत्वा संपूज्य नरकेसरीम् प्राप्नुवन्ति नरा राज्यम् स्वर्गम् मोक्षम् च दुर्लभम् नरसिंहम् नरो दृष्ट्वा लभेदभिमतम् फलम् निर्मुक्त सर्वपापेभ्यो विष्णुलोकम् स गच्छति सकृद्दृष्ट्वा तु तम् देवम् भक्त्या सिंहवपुर्धरम् मुच्यते चाशु भैर्दुःखैर् जन्मकोटे समुद्भवैः संग्रामे संकटे दुर्गे चोरव्याघ्रादि पीडिते कांतारे प्राणसंदेहे विषवह्नि जलेषु च राजाधिभ्य समुद्रेभ्यो ग्रहरोगादि पीडिते स्मृत्वा तम् पुरुषः सर्वै राजग्रामैर्विमुच्यते सूर्योदये यथा नाशम् तमोभ्येति महत्तरम् तथा सन्दर्शने तस्य विनाशम् यान्त्युपद्रवाः तथा सन्दर्शने तस्य विनाशम् यान्त्युपद्रवाः गुटी कांचन पाताल पादुके च रसायनम् नरसिंहे प्रसन्ने तु प्राप्नोत्यन्यांश्च वांछितान् यान् यान् कामान् अभिध्यायन् भजते नरकेसरीम् तांस्तान् कामान् वाप्नोति नरो नारस्यत्र संशयः तांस्तान् कामान् वाप्नोति नरो नास्त्यत्र संशयः दृष्ट्वा तम् देवदेवेशम् भक्त्या पूज्य प्रणम्य च दशानामश्वमेधानाम् फलम् दश गुणम् लभेत् पापैः सर्वैर्विनिर्मुक्तो गुणैः सर्वैरलङ्कृतः सर्वकाम समृद्धात्मा जरा मरण वर्जितः सौवर्णेन विमानेन किंकिनी जालमालिना सर्वकाम समृद्धेन कामगेन सुवर्चसा तरुणादित्यवर्णेन मुक्ताहारावलम्बिना दिव्यस्त्री शतयुक्तेन दिव्यगंधर्वनादिना कुलैक विंश मुद्धृत्य देववन् मुदित सुखी स्तूयमानोऽप्सरोभिश्च विष्णुलोकं व्रजेन्नरः भुक्त्वा तत्र वरान् भोगान् विष्णुलोके द्विजोत्तमाः गंधर्वैरप्सरैर्युक्तः कृत्वा रूपं चतुर्भुजम् मनोह्लादकरं सौख्यं यावदाभूत संप्लवम् पुण्यक्षयादि हायातः प्रवरे योगीनां कुले चतुर्वेदी भवेद्विप्रो वेदवेदाङ्गपारगः वैष्णवं योगमास्थाय ततो मोक्षमवाप्नुयात् इति श्रीब्राह्मे महापुराणे अष्टपञ्चाशत्तमोऽध्यायः।